अग्रे गच्छामः। अस्य अध्यायस्य षष्ठः अन्तिमः खण्डः अस्ति। अत्र तिसृणां संज्ञानाम् अर्थः कः इति ज्ञातुं वयं प्रयत्नं कुर्मः। संहिता, संयोगः, पदम् इति संज्ञात्रयम्। इदं लघुसिद्धान्तकौमुद्याः संज्ञाप्रकरणमस्ति। अत्र व्याकरणशास्त्रे उपयुक्तानां प्रमुखसंज्ञानां ज्ञानं प्राप्तुं वयं प्रयतमानाः स्मः। इत् संज्ञाविषये ज्ञातं, ततः ह्रस्वदीर्घप्लुताः, उदात्तानुदात्तस्वरिताः, अनुनासिकः इत्येताः संज्ञाः ज्ञाताः। ततश्च सवर्णसंज्ञा ज्ञाता। सवर्णसंज्ञां ज्ञातुं अस्माभिः स्थान प्रयत्न इत्यादीनां ज्ञानम् अपेक्षितमासीत्, किन्तु तत्र वस्तुतः संज्ञा अस्ति सवर्णसंज्ञा। ततः सवर्णग्रहणम् अपि ज्ञातम्। इदानीं तिस्रः संज्ञाः अग्रे सन्ति, संहिता, संयोगः, पदम् इति। प्रायः परिचितानि एव पदानि, किन्तु शास्त्रीयरीत्या एतेषाम् अर्थः कः, सूत्रं किम् इति ज्ञातव्यम्। परसन्निकर्षः संहिता इति संहिता संज्ञा विधायकं सूत्रम्। प्रथमाध्यायस्य चतुर्थपादे इदं सूत्रं विद्यते। अर्थः उच्यते लघुकौमुद्यां, वर्णानाम् अतिशयितः सन्निधिः संहिता संज्ञः स्यात् इति। परः, सन्निकर्षः, संहिता इति पदत्रयम् अनुवृत्तिः नास्ति। सर्वाणि प्रथमान्तानि पदानि। संहिता इति संज्ञा। का संहिता? परः सन्निकर्षः। सन्निकर्षः नाम किं? सन्निधिः, सामीप्यं, क्लोज्नेस् इत्युच्यते। कीदृशं सामीप्यं? परः सन्निकर्षः, परः अतिशयितः। केषां सामीप्यम् इति सूत्रे नोच्यते, किन्तु शब्दशास्त्रम् इत्यतः अत्र वर्णाः एव भवन्ति, अन्ये केऽपि न भवन्ति इत्यतः वर्णानाम् अतिशयितः सन्निधिः संहिता संज्ञः स्यात् इति सूत्रार्थः दीयते। संज्ञासूत्रेण संहिता इति संज्ञा उच्यते। संहिता इति किमपि साक्षात् द्रष्टुं न शक्यते. इट इज an abstract concept. Closeness of letters while pronouncing is called samhita. सन्निकर्षः, सामीप्यम् इत्यर्थः। परः नाम अतिशयितः. There is a typing error here. अतिशयितः, अतिशय is extreme, बहु. समीपं, सन्निकर्षः, सामीप्यम्। अत्यन्तं समीपे सन्ति चेत् परस्परं वर्णाः, तत्र संहिता इत्युच्यते। यथा यत्किमपि वयं पदं स्वीकुर्मः, यथा फलम् इति अहं वदामि चेत् तत्र कति वर्णाः सन्ति? फकारः, अकारः, लकारः, अकारः, मकारः, एवं पञ्चवर्णाः सन्ति। किन्तु मया फ, अ, ल, आ, म इति उच्चारणं न क्रियते। कथं क्रियते? फलम् इति उच्चारणं क्रियते। एवं च अत्र सर्वेषां वर्णानां परस्परं संहिता अस्ति। सर्वेषु पदेषु सर्वेषां वर्णानां परस्परं संहिता अस्ति। कुत्र नास्ति तर्हि इति चेत् फलम् इत्युक्त्वा मध्ये किञ्चित् विरामं दत्त्वा खादति इति उच्यते चेत् फलं खादति. That pause in between is an indicator of the break in संहिता. अत्र तदर्थमेव अत्र चिह्नम् उपयुक्तम् अस्ति. अत्र सर्वे वर्णाः समीपे सन्ति. अतिशयितः सन्निधिः अस्ति, अतः संहिता. अत्र तु मकारस्य खकारस्य संहिता नास्ति. फलम् इत्यत्र वर्णानां सामीप्यम् अस्ति. खादति इति वदामि चेत् तत्रापि सर्वेषां वर्णानां परस्परं सामीप्यम् अस्ति. मकारस्य खकारस्य फलं
खादति इत्युच्यते चेत् तत्र मकारस्य खकारस्य च संहिता नास्ति इत्युच्यते। अत्रैव यदि विरामं विना फलं खादति इत्युच्यते चेत् तत्र पुनः संहिता अस्ति। फलं खादति यदि परस्परं तत्र मध्ये विरामं विना वदामः चेत् तत्र संहिता अस्ति। संहिता अस्ति चेत् सन्धिः भवितुम् अर्हति। प्रायः सन्धेः सन्दर्भे एव अस्माभिः संहिता शब्दः श्रुतः। अग्रिमाध्याये संहितायाः विषये इतोपि केचन अंशाः ज्ञायन्ते। अधुना तु सन्धिविषये अत्र प्रदर्शितम् उदाहरणार्थं यत्र संहिता अस्ति तत्र कदाचित् परिवर्तनं भवति। एवम् अनुस्वारः भवति। वस्तुतः तत्र फलं खादति इत्यत्र ङकारः, यदा संहिता अस्ति तत्र फलं खादति इति भवति। सः ङकारः संहिता अस्ति इत्यतः तत्र सन्धिं कृत्वा तत्र ङकारः उत्पद्यते। तत्र सामीप्यं यदस्ति सन्निहित उच्चारणं तस्यैव संहिता इति नाम दीयते व्याकरणे। संहिता अस्ति चेत् सन्धिः भवति इति सन्धिसूत्राणि संहितायाम् इति अधिकारे प्रोक्तानि पाणिनिना। अर्थात् संहितायां सत्याम् एवं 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 परिवर्तनं भवति। So संहिता is given as a precondition for sandhi. परः सन्निकर्षः संहिता इति संहिता संज्ञा भवति। द्वितीया संज्ञा अद्य अधीयमाना अस्ति संयोगः इति। हलोनन्तराः संयोगः इति संज्ञासूत्रं प्रथमाध्यायस्य प्रथमपादे सप्तमम् इदं सूत्रम्। अत्रापि अनुवृत्तिः नास्ति। हलः अनन्तराः संयोगः इति त्रीणि प्रथमान्तानि पदानि। अज्भिः अव्यवहिताः हलः संयोगसंज्ञाः स्युः इति सूत्रार्थः। कः अर्थः? हलः, हल् हलौ हलः व्यञ्जनवर्णाः कीदृशाः? अनन्तराः। न अन्तर अनन्तर। अन्तरशब्दस्य मध्ये व्यवच्छेदः इत्यर्थः। अन्तरः नास्ति, अनन्तरः। यत्र द्वयोः व्यञ्जनवर्णयोः मध्ये व्यवच्छेदकं किमपि नास्ति तत्र संयोगः अस्ति इति उच्यते। अज्भिः अव्यवहिताः हलः। द्वयोः व्यञ्जनवर्णयोः मध्ये भङ्गः इति चेत् कः वर्णः भवितुमर्हति? अज्वर्णः एव भवितुमर्हति। अतः अज्भिः अव्यवहिताः हलः संयोगसंज्ञाः स्युः इत्युच्यते। इदं संज्ञासूत्रम् अनेन संयोग इति संज्ञा दीयते। हल् इत्युक्ते व्यञ्जनम्, अन्तरं व्यवधानं सेपरेशन्। न विद्यते अन्तरं येषां ते अनन्तराः। ये कन्नड मातृभाषा येषाम् अस्ति कन्नडभाषा तत्र अनन्तरशब्दः भिन्ने अर्थे कन्नडभाषायां प्रयुज्यते। आफ्टर्वर्ड्स् लेटर् इत्यर्थे प्रयुज्यते। एतन्मूलकः शब्दः किन्तु सः अर्थः अत्र न। कृपया अवधानं यच्छन्तु। अनन्तरशब्दस्य आफ्टर्वर्ड्स् लेटर् इत्यर्थः न, अपितु न विद्यते अन्तरं व्यवधानं येषां ते अनन्तराः। येषां ययोः द्वयोः व्यञ्जनयोः मध्ये व्यवधायकरूपेण अज्वर्णः नास्ति इत्यर्थः। उदाहरणं पश्यामः। कृष्ण इति पदमस्ति। तत्र के वर्णाः सन्ति? ककारः, ऋकारः, षकारः, णकारः, अकारः। अत्र ककारः षकारः इति हल् वर्णौ स्तः, किन्तु मध्ये किमस्ति?
ऋकारः अज्वर्णः अस्ति तर्हि अत्र संयोगः नास्ति किमर्थम् अज्भिः व्यवहितौ हलौ द्वयोः हल्वर्णयोः मध्ये अज्वर्णः अस्ति अतः अत्र संयोगः नास्ति यदा तु शकारं नकारं चिन्तयामः शकारः हल् नकारः अपि हल् तयोः मध्ये अज्वर्णः नास्ति अतः शकार नकारयोः संयोग संज्ञा अस्ति so संयोग संज्ञा is for the set of sh and na together they are called sanyoga two letters two consonants vyanjanas together that is without a vowel in between is called संयोग संयुक्ताक्षरम् इत्यपि सामान्यतः व्यवहारः अस्ति तत्र संज्ञासूत्रमस्ति हलोऽनन्तरा संयोगः इति तत्र साक्षात् संयोगः कुत्र प्रयुज्यते सर्वत्र भवति संयोगः भाषायां बहुषु पदेषु भवति कदाचित् संयोग संज्ञाम् आश्रित्य तत्र कार्यं विधीयते व्याकरणे अतः संयोगः इति संज्ञा भवति शकार नकारयोः संयोग संज्ञा अस्ति इति ज्ञातव्यम् तृतीया संज्ञा अस्ति पदम् इति अत्र एतद् बहु मुख्यं विशिष्य पाणिनीय व्याकरणस्य विषये किं शास्त्रीयं पदम् इति सामान्यतः पदम् इत्युक्ते वर्ड इति अस्माभिः सामान्यतः ज्ञानं भवति किन्तु व्याकरणानुगुणं पदम् इत्युक्ते सुप् तिङन्तं पदम् इति सुबन्तं तिङन्तं च पदसंज्ञं स्यात् इति सूत्रार्थः सुप् तिङ् अन्तं इति एकं पदं पदम् इति अपरं पदं पदद्वयमस्ति अत्र सुप् तिङन्तं पदं पदम् इति प्रथमा विभक्तौ एकवचनं पदसंज्ञा अनेन सूत्रेण दीयते किं पदम् इति चेत् सुप् तिङ् अन्तं सुपश्च तिङश्च अन्ते यस्य तत् सुप् तिङन्तं तत्र सुबन्तं तिङन्तम् इति भागद्वयमस्ति सुबन्तं नाम किं सुप् इति प्रत्ययाः सन्ति सु औजस् अम्मौच्छस् टाभ्याम्भिस् ङेभ्याम्भ्यस् इत्यादि 21 प्रत्ययाः सन्ति यदि प्रत्ययानाम् आवलिं द्रष्टुमिच्छन्ति तर्हि चतुर्थाध्यायस्य प्रथमपादस्य द्वितीयं सूत्रं स्वौजसमौच्छष्टाभ्याम्भिस् ङेभ्याम्भ्यस् ङसिभ्याम्भ्यस् ङसोसां ञोस् सुप् इति सूत्रेण 21 प्रत्ययाः दीयन्ते एते प्रत्ययाः सर्वेषु नामपदेषु श्रूयन्ते यदा वयं रामः रामौ रामाः रामं रामौ रामान् इत्यादि वदामः शब्दरूपाणि वदामः किमर्थं तत्र शब्दरूपाणि सन्ति इति चेत् राम इत्यस्मात् प्रातिपदिकात् एते 21 प्रत्ययाः योज्यन्ते सो प्रथमातः सप्तमी पर्यन्तं 7 विभक्तयः एकैकस्यां विभक्तौ अपि एकवचनं द्विवचनं बहुवचनम् इति 3 वचनानि एवं च 21 प्रत्ययाः सन्ति सर्वेभ्यः प्रातिपदिकेभ्यः एते प्रत्ययाः भवन्ति एते प्रत्ययाः यस्य शब्दस्य अन्ते सन्ति ते सुबन्ताः इति उच्यन्ते सुबन्तं पदं भवति एनी सुबन्त is called a pada एवमेव तिङ् इति 18 प्रत्ययाः सन्ति तिप्तस्थि सिप्तस्थ मिब्वस्मस् ताताञ्झ थासाथान्ध्वम् इड्वहि महिङ् इति 18 प्रत्ययाः तृतीयाध्याये चतुर्थपादे इदं सूत्रमस्ति तेन तिङ् इति प्रत्ययः दीयते तिङ् प्रत्ययाः सर्वेभ्यः धातुभ्यः भवन्ति पठति पठतः पठन्ति इति वन्दते वन्देते वन्दन्ते इति
यानि धातुरूपाणि अस्माभिः उच्यन्ते सर्वेषु लकारेषु सर्वेषां गणानां सर्वत्रापि एते 18 प्रत्ययाः सन्ति तिङ् प्रत्ययाः। अतः तिङ् यस्य अन्ते अस्ति तत् तिङन्तं भवति। तिङन्तम् अपि पदं भवति। सुबन्तं तिङन्तं च पदसंज्ञं स्यात् इति सूत्रस्य अर्थः। यथा राम इति प्रातिपदिकम्। प्रातिपदिकं नॉमिनल रूट इत्युच्यते। तस्मात् सु इति प्रत्ययः, एषः प्रत्ययः सुप् इति आवल्याम् अस्ति। अतः एषः सुप् प्रत्ययः। योजनेन रामः इति रूपं भवति। इदं सुबन्तं। सुप् अन्ते यस्य तत् सुबन्तम्। अतः इदं पदं भवति। रामः इति पदं, रामौ इति पदं, रामाः इति पदं, हरिः हरी हरयः इत्यादीनि पदानि। केवलं प्रातिपदिकम् अस्ति चेत्, केवलं राम इति स्वीकुर्मः चेत् तत् पदं न भवति। किमर्थं? तत्र कोऽपि प्रत्ययः नास्ति। अतः सुप् प्रत्ययस्य योजनेन तत्र पदं भवति। प्रत्ययः नास्ति चेत् तत् पदं न। एवं तिङन्तेषु पश्यामः चेत् पठ इति धातुः इत्युच्यते। वर्बल रूट इज कॉल्ड धातु। तस्मात् तिप् इति प्रत्ययः। एषः प्रत्ययः तिङ् आवल्याम् अस्ति। पठ तिप् पठति इति भवति। इदं तिङन्तं। तिङ् अन्ते यस्य तत् तिङन्तम्। अतः इदं पदं भवति। केवलं धातुः पठ इत्यस्ति चेत् तत् पदं न भवति। अस्माभिः संस्कृते अन्यानि बहुविधानि पदानि उपयुज्यन्ते। यथा कृदन्तः इत्युच्यते। वस्तुतः कृदन्तः कः इति चेत् हसित इति कृदन्तः। हस् धातुः क्त इति कृत् प्रत्ययः, तस्य प्रातिपदिकसंज्ञा भवति। केवलस्य कृदन्तस्य प्रयोगः अस्माभिः न क्रियते। तत्र किं क्रियते? पुनः तत्र सुप् इति प्रत्ययः योज्यते। अत एव हसितः अथवा हसितम् इति रूपं भवति। तदेव पदं भवति। सर्वेभ्यः कृदन्तेभ्यः सुप्रत्ययानां योजनं भवति। गतवान् इति वदामि चेत् तत्र गत गम् इति धातुः, क्तवतु इति कृत् प्रत्ययः, पुनश्च सुप्रत्ययः अस्ति। यः कोऽपि कृदन्तः भवतु, तत्र सर्वे कृदन्ताः सुबन्तत्वेन एव प्रयुज्यन्ते। केवलः कृदन्तः इति चेत् प्रातिपदिकं भवति। To actually use any kridanta, we have to add the supratyaya and make it a namapada. सर्वे कृदन्ताः सुबन्ताः भवन्ति। सुबन्तत्वेन एव तेषां प्रयोगः क्रियते। एवमेव तद्धितान्ताः। तत्रापि हनुमत् इत्यस्ति। हनुः अस्य अस्ति इति हनुमान् इत्युच्यते। तत्र हनु इति शब्दात् मतुप् इति प्रत्ययः। हनुमत् इति तद्धितान्त शब्दः। तस्मात् पुनः सुप्रत्ययस्य योजनं कृत्वा हनुमान् इति पदं भवति। दाशरथिः, वैनतेयः, यं कमपि तद्धितान्तं स्वीकुर्मः, तद्धितान्ताः अपि पृथक् न प्रयुज्यन्ते। तत्र सुप्रत्ययस्य योजनं भवति। अतः ते अपि सुबन्ताः एव। समासः अस्ति। गिरेः ईशः गिरीशः। गणानाम् ईशः गणेशः यत्किं वा भवतु, तत्र समस्तपदमस्ति गिरीश इति। केवलस्य समासस्यापि प्रयोगः नास्ति। तत्रापि सुप्रत्ययः अस्ति। अतः गिरीशः इति भवति। गिरीशः इत्येव पदम्।
गिरीश इति समस्तपदं स्वातन्त्र्येण तस्य प्रयोगः न भवति। अन्तिमः प्रश्नः अव्ययम् अव्ययम् अपि पाणिनीयव्यवस्थायां सुबन्तम् एव। अव्ययं प्रातिपदिकं भवति, तस्मात् सुप्रत्ययः क्रियते, तस्य लोपः भवति। To all avyayas we add the supratyaya and delete it purely to bring it into the vyavastha of pada. Atah avyayani api subantani. संस्कृते यत्किमपि पदं भवतु वाक्ये सर्वाणि सुबन्तानि अथवा तिङन्तानि भवन्ति। सुबन्तभिन्नं तिङन्तभिन्नं पदं पाणिनीयव्यवस्थायां नास्ति। Any word you use, any valid word that you use in the language has to be either subanta or tinganta. You cannot use any word, samasa, kradanta, tadhita, anything you cannot use without adding the supratyaya. So tingantanam vishaye सन्देहः न भवति, यतोहि तिङन्तं तु सर्वे वयं जानीमः दृष्ट्वा, किन्तु एते सर्वे अपि सुबन्ताः एव भवन्ति। पदं द्विविधम् एव, सुबन्तम् अथवा तिङन्तम्। Within subanta it can be kridanta, tadhitanta, samasa, etc. or avyaya, but they are all subantas. And any other kriya pada, dashasu lakareshu ये धातवः सन्ति अथवा निजन्ताः सन्नन्ताः। इदानीं निजन्तः कः? पाठय, पाठी इति वस्तुतः निजन्तः, किन्तु तस्य केवलं तथैव प्रयोगः न क्रियते। पाठयति इति तिङन्तं कृत्वा प्रयोगः क्रियते। चिकीर्षति, तत्रापि चिकीर्ष इति सन्नन्तः, केवलं चिकीर्ष इत्यस्य प्रयोगः नास्ति, चिकीर्षति इति तिङन्तं कृत्वा प्रयोगः क्रियते। अतः सर्वाणि पदानि भाषायां सुबन्तानि अथवा तिङन्तानि भवन्ति। एवं तिस्रः संज्ञाः अस्माभिः अद्य अधीताः। संहिता, परसन्निकर्षः संहिता इति संहिता संज्ञा विधायकं सूत्रम्। वर्णानाम् अतिशयितः सन्निधिः संहिता संज्ञः स्यात् इति सूत्रार्थः। वर्णानाम् उच्चारणकाले यत् सामीप्यं भवति तस्य संहिता इति नाम दीयते। हलोनन्तराः संयोगः इति संयोगसंज्ञा विधायकं सूत्रम्। अज्भिः अव्यवहिताः हलः संयोगसंज्ञाः स्युः। द्वयोः व्यञ्जनवर्णयोः मध्ये अज्वर्णः नास्ति चेत् तयोः द्वयोः व्यञ्जनयोः संयोगः इति संज्ञा भवति। पदम् इति संज्ञा, सुप् तिङन्तं पदम् इति सूत्रम्। सुबन्तं तिङन्तं च पदसंज्ञं स्यात्। पदं द्विविधं, सुबन्तं तिङन्तम्, उभयोः पदम् इति संज्ञा भवति। संहिता, तत् इति पदमस्ति चेत् तत्र तकार अकारयोः अकार तकारयोश्च संहिता विद्यते। इन्द्र इत्यत्र नकार दकारयोः मध्ये अच् नास्ति, दकार रेफयोः मध्ये नास्ति, अतः नकार दकारयोः संयोगः, दकार रेफयोः संयोगः। महेशः पुनः पठति इति वाक्यम्। अत्र महेशः इति सुबन्तं पदं, पुनः इति सुबन्तं पदं, पठति इति तिङन्तं पदं भवति। संज्ञानां कः उपयोगः इति चेत् अग्रे भिन्नेषु पाणिनीयसूत्रेषु संज्ञानाम् उपयोगः क्रियते। All names given are for use. संज्ञासूत्राणि बहुत्र विधिसूत्रेषु उपयुज्यन्ते। यथा पदम् अस्ति चेत् पदान्ते किमपि कार्यम् उच्यते, तत्र पदं वा न वा इति अस्माभिः ज्ञातव्यम्। एवमेव संयोगः, संयोगान्तस्य लोपः, संयोगस्य अन्ते यः वर्णः तस्य लोपः भवति इत्युच्यते। एवमेव संहितायां
इको यणचि संहिता अस्ति चेत् इकः स्थाने यण् भवति इत्येवं संज्ञाः उपयुज्य पाणिनिना भिन्नानि कार्याणि अग्रे उच्यन्ते। अग्रिमप्रकरणादारभ्य अस्माभिः सन्धि विचारः क्रियते। तत्र एतत् संज्ञा प्रकरणं। सो दिस् वास् जस्ट अ प्रिफेस्। अत्र संज्ञाः ज्ञाताः। कथं वस्तुतः व्याकरणशास्त्रे किमपि कार्यं क्रियते इति अग्रिमप्रकरणे वयं जानीमः। तत्र अभ्यासः अस्ति। अभ्यासानन्तरं मुख्या उद्घोषणा अपि अस्ति। I think we have enough time today, but anyway, request you all to please stay. There is an important announcement after we do the exercise. So before that, let me quickly take a few questions if there is anything completely relevant. There are some questions which are a repeat from last class. So संहिता सन्धिः इति भिन्नं वा आम् निश्चयेन भिन्नम्। अग्रिम अध्यायस्य प्रथमभागे तदेव अधीयते कः भेदः इति। संहिता इति भिन्नं, सन्धिः इति भिन्नम्। वेदस्य प्रथमभागः संहिता तस्यापि अयमेव अर्थः वा निश्चयेन न। पाणिनीयाः संज्ञाः सर्वाः पाणिनीयव्याकरणे एव उपयुज्यन्ते। अन्यत्र अयमेव शब्दः अस्ति चेत् तस्य अर्थः प्रायेण भिन्नः एव भवति। यथा वृद्धिः, व्याकरणे वृद्धिशब्दस्य आ ऐ औ इत्यर्थः, अन्यत्र तु वृद्धिः इत्यस्य वर्धनम् इत्यर्थः। एवं संहिताशब्दस्य तत्र भिन्नः अर्थः। वेदसंहिता, ऋक्संहिता, यजुस्संहिता इत्यादिषु तस्य भागस्य तन्नाम, तस्य अस्य च सम्बन्धः नास्ति। किन्तु वेदे संहिता पाठः इत्युच्यते। अर्थात् एवं किं कंटिन्यूअस रेंडरिंग अदर देन द जटा एट्सेट्रा। विकृतिपाठः प्रकृतिपाठः इति तत्र एतादृशः एव अर्थः। किन्तु यत्र वेदसंहिता इत्युच्यते तत्र अयम् अर्थः इति न। संहिता शब्दः स्त्रीलिङ्गे भवति, अत एव संहितायां सत्याम् इति आकारान्त स्त्रीलिङ्गशब्दः। तत्र वचननिर्देशे कुत्रचित् दोषः अस्ति इति मन्ये। अहं परिष्करोमि। यथा सुप्तिङन्तं पदम् इत्यत्र सम्यक् अस्ति। हलः इत्यत्र प्रथमा विभक्तौ बहुवचनं तत्। सो क्षम्यताम्, अहमेतत् अनन्तरं परिष्करिष्यामि। अस्ति चेत् हलः अनन्तराः इति बहुवचनं संयोगः एवमेव तत्रैव। कुत्र गताः प्रश्नाः? संयोगः इति संज्ञा एकवचने भवति, किन्तु संयोगे एकः एव हल् न भवति। द्वयोः संयोगः भवति, कदाचित् त्रयाणां संयोगः भवति। अत एव तत्र बहुवचनं प्रयुक्तमस्ति। अनन्तराः हलः, एकः हल् अस्ति चेत् तत्र संयोगः भवितुं नार्हति। द्वौ भवेयुः अथवा बहवः, अत एव तत्र बहुवचनं प्रयुक्तमस्ति। शब्दः पदम् अनयोः कः भेदः? इति प्रश्नः। शब्दः इति पदम् इति व्याकरणशास्त्रे पारिभाषिकं पदं, विशिष्ट संज्ञा अस्ति। सुबन्तं तिङन्तम् एव पदम्। अन्यत्र शब्दः इति उच्यते। यथा राम शब्दः। सो राम शब्दः इट इज जस्ट ए वर्णसमुदायः इत्येव अर्थः। तस्य पदत्वं नास्ति। यदा सुप्रत्ययस्य अथवा तिङ् प्रत्ययस्य योजनं क्रियते तदा एव तत्र पदसंज्ञा भवति। ओके, अन्ये केचन प्रश्नाः सन्ति, तेषाम् उत्तरम् अहं दास्यामि। I will update it in the
शीट्। इदानीम् अभ्यासः एतेषु पदेषु संयोगः अस्ति वा? अस्ति चेत् कयोः वर्णयोः संयोगः? सो अत्र श्रीरामः इत्यत्र संयोगः अस्ति वा इति प्रश्नः। संयोगः अस्ति वा इत्येव प्रश्नः, संहिता अस्ति वा इति प्रश्नः न। सर्वेषु पदेषु संहिता भवत्येव। So you cannot pronounce a word, a single word without a samhita. अस्य विषये अग्रेपि पश्यामः। श्रीरामः इत्यत्र संयोगः अस्ति वा? संयोगः इत्युक्ते अज्भिः अव्यवहिताः हलः। So consonants without a ach letter in between. भानुमति भगिनी, please unmute yourself. Issue plus ra. There it is samyoga. शकार रेफयोः। सो श्रीरामः इत्यत्र संयोगः अस्ति। श ऋ शकार अस्ति, रेफः मध्ये अन्यः कोऽपि स्वरवर्णः नास्ति, अतः संयोगः अस्ति। शकार रेफयोः संयोगः। तदनन्तरम् ईकारः अस्ति। संयोगं ज्ञातुं सर्वदा वर्णविभागः ज्ञातव्यः। It is a very fundamental concept. I assume all of you are familiar. तत्र श्रीरामः इत्यत्र के वर्णाः सन्ति? शकारः अस्ति, रेफः अस्ति, ईकारः, श ऋ ई श्री। रा इत्यत्र रेफः, आकारः। ततः मकारः, अकारः। अत्र बहूनाम् अत्र म इत्यत्र एक एव वर्णः इति भ्रमः भवति। तत्र मकारः अस्ति, अकारः अस्ति, विसर्गः अस्ति। अतः एवं वर्णविभागं कृत्वा शकाररेफयोः मध्ये कोऽपि स्वरवर्णः नास्ति। तदनन्तरं भवति चेत् चिन्ता नास्ति। श र अन्तरं नाम मध्ये व्यवधानं नास्ति इत्यतः शकाररेफयोः संयोगः तत्र अस्ति। अग्रे दाशरथिः। उमा भगिनी, उमा भगिनी श्रूयते वा? नमस्ते भगिनी। दाशरथिः संयोगः नास्ति। संयोगः नास्ति। सम्यक्। के वर्णाः सन्ति? द प्लस आ, श प्लस अ प्लस रेफ प्लस अ प्लस थ प्लस ईकार विसर्ग। सम्यक्। सो एवञ्च दकार शकारयोः मध्ये आकारः अस्ति। शकाररेफयोः मध्ये अकारः अस्ति। रेफ थकारयोः मध्येपि अकारः अस्ति। व्यवधानम् अस्ति। अव्यवहिताः हलः न सन्ति इत्यतः अत्र संयोगः नास्ति। लक्ष्मणः। सुहास देशपांडे। Please unmute yourself. नमो नमः। श्रूयते वा? श्रूयते। वदतु। अत्र संयोगः अस्ति। क श वर्णयोः क श एतयोः वर्णयोः शकार द्वयोरेव वा? क श। क श। कः शकारः? श। श मूर्धन्यशकारः। मूर्धन्यशकारः श। क श म मकारः अपि अस्ति। अतः क श म
इति संयोगः त्रयाणामपि व्यवधानं नास्ति मध्ये अज्वर्णेन, अतः अत्र संयोगः अस्ति। धन्यवादाः। एवञ्च क्ष इति एकः वर्णः न, ककार षकारयोः संयोगः, पुनश्च तत्र षकार मकारयोः संयोगः, एवञ्च अत्र संयोगः अस्ति इति स्वीक्रियते। अग्रिममस्ति एतेषु कानि पदानि, पदसंज्ञा कस्य अस्ति इत्यर्थः। वीणा भगिनी श्रूयते वा? आम्। वदामि पदम् अस्ति, किमर्थम् इत्युक्ते पदम् अस्ति, तिङन्तप्रत्ययः अस्ति, वदामि वदावः वदामः, अतः पदम् अस्ति। वदामि इति तिङन्तं, तत्र धातोः तिङन्तम्। आम्, एकनिमिषं भगिनी, एकनिमिषम्। अहं भवत्याः फैन् अभवम्। बहु सम्यक् पाठयति, तत् अहं वक्तुम् इच्छामि। धन्यवादाः। धन्यवादाः। वदामि इति तिङन्तत्वात् तस्य पदम् इति संज्ञा अस्ति। सुगन्धा श्रीधर। हरि ओम्, नमस्ते। कृ पदं नास्ति यतोहि धातुः भवति। कृ इति केवलं धातुः, तत्र प्रत्ययः न योजितः, अतः पदं नास्ति, केवलं धातुः एषः। तत्र तिङ् प्रत्ययं योजयामः चेत् करोति, अकरोत्, करिष्यति इत्यादि तिङन्तपदानि भवन्ति। अत्रैव तृच् इति प्रत्ययं योजयामः चेत् कर्तृ इति कृदन्तं भवति। तत्र पुनः सुप्रत्ययं योजयामः चेत् कर्ता, कर्तारौ, कर्तारः इति सुबन्तपदम् अपि भवति, केवलं कृ इति पदं नास्ति। एवम् इति अग्रिमम् अस्ति। रोहन् महोदय। नमस्ते भगिनी। अत्र एवम् इति अव्ययं भवत्याः कथनानुसारं अत्रापि इदमपि पदम् अस्ति, यतः तत्र सु इति प्रत्यय योजयित्वा लोपी क्रियते, लोपः क्रियते। अव्ययम् अपि पदं भवति, सुबन्तं पदं भवति। सर्वाणि अव्ययानि प्रातिपदिकानि तत्र सुप् इति प्रत्ययस्य योजनं भवति। अव्ययादाप्सुपः इति सूत्रमस्ति, तेन सुप्रत्ययस्य लोपः भवति, अतः अत्र पदम् अस्ति। गृहकार्ये एकः प्रश्नः, संयोगः अस्ति वा इति। अपरः, पदानि कानि इति। अभ्यासं कुर्वन्तु। भानुवासरे अभ्यासस्य चर्चा भवति। अग्रिमपक्षस्य नाम सप्ताहद्वयस्य इयं योजना। भानुवासरे अभ्यासस्य चर्चा अस्ति। सोमवासरे 29 दिनाङ्के अस्य अध्यायस्य सारांशः, अध्यायः समाप्तः, अध्यायस्य सारांशः उच्यते। तत्र प्रश्नाः सन्ति चेत् तेषाम् उत्तरं दास्यामि। अग्रिम शुक्रवासरे, शनिवासरे च परीक्षायाः विषये उच्यते। द्वितीया परीक्षा भवति। तदनन्तरं भानुवासरे विरामः अस्ति, तद्दिने सरस्वती पूजा भवति। ततः सोमवासरे विजयदशमी दिने अस्माकं कश्चित् विशेषकार्यक्रमः अस्ति, तस्य विषये वदामः। कृपया सर्वे तत्र उपस्थास्यन्तु, उपस्थानं भवतु सर्वेषाम् इति प्रार्थये। तदनन्तरं शुक्रवासरे अद्यारभ्य पक्षः भवति। तत्र तृतीयाध्यायस्य आरम्भं कुर्मः इति भविष्यति. So we have class this Sunday for exercises, coming Monday for a summary of chapter 2 and a question answer session. Next weekend will be the exam.
After that, there is a small break and we will start the third chapter on 30th of October. परीक्षा विषये सर्वैः परीक्षा दातव्या निश्चयेन, एतत्तु पुनः वक्तव्यं नास्ति. प्रथमः द्वितीयः अध्यायः उभयं योजयित्वा एव परीक्षा. लघुसिद्धान्तकौमुद्याः सम्पूर्णं संज्ञाप्रकरणम्. व्याकरणे पुरातनं त्यक्त्वा अग्रे गमनम् इत्यनेन न किञ्चित् प्रयोजनम्. Focus will be on the second chapter. Like majority questions will be from the second chapter. किन्तु प्रथमाध्यायस्य अपि प्रश्नाः निश्चयेन भवन्ति. सर्वं पठित्वा सर्वं मनसि स्थापनीयम् इत्येव आशयः. पुनः अत्रापि बहुविकल्पप्रश्नाः, मल्टिपल चॉइस प्रश्नाः एव, किमपि लेखनीयं नास्ति. यथा प्रथमाध्यायस्य परीक्षा कृता समानरीत्या गूगल फॉर्म्स द्वारा परीक्षा भविष्यति. अत्रापि बहूनां क्लेशः मा भूत् इति समयद्वये परीक्षा अस्ति. कृपया सावधानं पश्यन्तु. शुक्रवासरे सायंकाले वर्गसमये, so next Friday the same time as we would have class, so 6:30 to 7:30 परीक्षा भवति. अथवा शनिवासरे प्रातः, न तु शुक्रवासरे प्रातः. गतपर्याये भानुवासरे एकस्मिन्नेव दिने प्रातः सायम् इति आसीत्. अत्र भारतीय समयानुगुणं शुक्रवासरे सायम् अथवा शनिवासरे प्रातः. ये तु अमेरिका देशे वसन्ति तेषां कृते प्रायः शुक्रवासरे प्रातः अथवा सायम् इति भवति. वेबिनार रजिस्ट्रेशन लिंक अस्ति. कृपया सम्यक् दृष्ट्वा यदिच्छन्ति तस्य चयनं कुर्वन्तु. तत्र पुनः मया सम्यक् चयनं न कृतम् इत्यादि न पृच्छन्तु. प्लीज, इट्स अ very difficult task for us to respond to such requests. We do not have that many resources. Please be careful when you select. There is a drop down box right at the top. So by default it says Friday, but if you click on it you will get the other option called Saturday. Please think beforehand and then choose whichever is convenient for you. Okay, you can choose here. Slide, the dates, English dates are incorrect. Incorrect, Shushu. Okay. 26, 27 it says. You might want to correct it. The English dates. English. Okay. Yeah, sorry. Yes. Copy paste is always a problem. So 23rd October and 24th October. I am very sorry. Please don't get confused. Okay. So kripaya drishtva yadichanti tat. So I would just like to reiterate, attending the test is compulsory. Last time we were not very strict, so there were quite a few of them who could not attend, but you are continuing. This time, extremely sorry if you don't attend the test. Please don't attend the live classes henceforth. It doesn't make any sense. Abhyasah yat adhitam tasya संग्रहार्थम अस्ति. एतद्विना अग्रे गमनेन किमपि प्रयोजनं नास्ति. So you have to attend the test compulsorily. Please use the same email ID that you are using right now. गत पर्याये बहूनाम् एवम् आसीत् यत् परीक्षायाः ID भिन्नं. What happens is your marks will not get registered to your account. We will think that you have not attended the test and we will cancel the registration. Please make sure to use the same email ID. Also, please enter the email ID correctly when you are filling both the webinar registration and the Google Forms. There were so many forms last time which had something like gmail, gmail.com or gmail.cim. Such errors are very, very difficult to spot and for us to understand that there is an error. So please make sure your email ID is correct. If you have a genuine reason, and the reason is not that you need more time to prepare or any such thing,
यदि किमपि विशिष्टं कारणम् अस्ति तर्हि कृपया परीक्षायाः पूर्वमेव सूचयन्तु। परीक्षानन्तरं न शक्तम् इति न वदन्तु। परीक्षायाः पूर्वं कारणम् अस्ति चेत् सूचयन्तु। एवमेव येषां क्लेशः आसीत्, if you have a difficulty because of your age. So I know there are many people who are attending the course at an advanced age. If you have technical difficulties because of that, okay, so please write to me. I will see what we can do. Request as far as possible, please do take the Google Forms because it is the easiest for us, so that the marks are also, you get the marks automatically. It also gets entered automatically into our records. That is the easiest. But if you have a genuine difficulty, we will be glad to help. Kripaya email mahyam likhantu soumya.krishnapur@vyomalabs.in. Please write to my email ID if you have any problem. We will see what we can do. Okay. Also, अत्र अध्ययनसामग्री विषये पुनः पुनः पृच्छ्यते. तत्र प्रथमाध्याये अन्ते प्रश्नाः आसन्, टिप्पणी इत्यादि दीर्घप्रश्नाः. तेषाम् उत्तराणि वस्तुतः सप्ताहात् पूर्वमेव मया आरोपितानि, वक्तुं विस्मृतवती. यदि कोर्स पेज गत्वा तत्र अध्यायसंक्षेपः इत्यस्ति, तत्र अध्यायसंक्षेपे तत्र पश्यन्ति चेत् आन्सर्स् टु द एक्सर्सैस् इत्यस्ति. तत्र शारदा भगिन्या एव लिखितमस्ति. तत्र कथं भवेयुः प्रश्नानाम् उत्तराणि इति. सर्वेषां प्रश्नानाम् उत्तराणि सन्ति, अतः ये इच्छन्ति तद् द्रष्टुमर्हन्ति. So these can be slightly different from this, your answers, but they should ideally cover all the points that have been covered here, especially for sutrartha, katham lekhaniyam, katham udaharanam datavyam ityadi pashyantu. सर्वेषां पाठानां लिंक पुनः पृच्छ्यते. सर्वेषाम् अभ्यासानाम् उत्तरसङ्कलनम् अत्र. So there is this study material or resources contributed by students, where many of them are doing a very good job of compiling many information. Like say there is this spreadsheet which has the links to all recordings, exercises and so on. So please make use of these. There is also a sheet which compiles the exercise answers. Sarve abhyasaha tesham uttarani ekasmin eva file madhye atra diyante. So along with the date, if you just go there, all the exercises have been compiled by Bhagini. So you can go and make use of these resources as much as possible. Maukhikabhyasasya api ubhayoho vargayoho, along with an audio and the script, it is there. So if you just click on it, you will get the shloka along with the audio. Okay. And Maheshwara Sutranam Vishaye तत्र सर्वे प्रत्याहाराः सन्ति. प्रत्येकं वर्णस्य तत्र स्थानं, यत्नः इत्यादि अपि तत्रैव योजितमस्ति. तत्र स्थानयत्न विवेकः इत्यस्ति. सो तत्र इकारः दृश्यते चेत् तस्य किं स्थानं, कः प्रयत्नः इत्यादि. So all these are always available in the course page. It just requires you to sign in and then click on that lesson. So request you to please make use of these resources. Yena akshara samamnayam adhigamya maheshwarat katsnam vyakaranam proktam tasmai paninaye namaha. Vakyakaram vararuchim bhashyakaram patanjalim paninim sutrakaram cha pranatosmi munitrayam. नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीय प्रवेशाय लघुसिद्धान्तकौमुदीम्. So I will send you an email with the details to the exam, and they will also be posted in the course page along with the link to register. Please make use of it.